हाँ एनीवे हरे कृष्णा। आज हम श्रीमद् भागवतम के 6.1.40 से आगे पढ़ेंगे। रिपीट आफ्टर मी। ओम नमो भगवते वासुदेवाय। ओम नमो नमो भगवते वासुदेवाय। वासुदेवाय। यमदूता ऊचुः। यमदूता यमदूता अभी वर्ड बाय वर्ड माता जी नीचे। वेद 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 प्रणिहितः प्रणीतः धर्मः धर्मः हि हि अधर्मः अधर्मः तत् विपर्ययः तद्विपर्ययः वेदः वेदः नारायणः साक्षात् नारायणः साक्षात् स्वयंभूः स्वयंभूः इति इति शुश्रुम। सुश्रुमा। अभी श्लोक में जाएंगे। वेद प्रणिहितो धर्मः वेद प्रणीहितो धर्मः धर्मः ह्यधर्मस् तद्विपर्ययः यधर्मस्तद्विपर्ययः ह्यधर्मस् तद्विपर्ययः यधर्मस्तद्विपर्ययः वेदो नारायण साक्षात् वेदो नारायण नारायण साक्षात् साक्षात् स्वयंभूर् इति शुश्रुम। स्वयंभूरिति शुश्रुमा। वेद प्रणिहितो धर्मः यधर्मस् तद्विपर्ययः वेद प्रणीहितो धर्मः यद्धर्मस्तद्विपर्ययः। और एक बार। वेद प्रणिहितो धर्मः ह्यधर्मस् तद्विपर्ययः वेद प्रणीहितो प्रणीतो धर्मः यद्धर्मस्तद्विपर्ययः। वेदो नारायण साक्षात् स्वयंभूर् इति शुश्रुम। वेदो नारायण साक्षात् स्वयंभूरिति शुश्रुमा। पूरा श्लोक। वेद प्रणिहितो धर्मः यधर्मस्तत् विपर्ययः वेदो नारायण साक्षात् स्वयंभूर् इति शुश्रुम। वेद प्रणीहितो धर्मः यद्धर्मस्तद्विपर्ययः वेदो नारायण साक्षात् स्वयंभूरिति सुषमा। Translation. The Yamadutas replied, that which is prescribed in the Vedas constitute dharma, the religious principles, and the opposite of that is irreligion. The Vedas are directly the Supreme Personality of Godhead Narayana and are self-born. This we have heard from Yamaraja. So first time we are going to listen to what Yamaduta is telling. Yamaduta uchuhu. Yamaduta uchuhu. Veda pranihito dharmaha.
वेद प्रणिहितो धर्मः वेद प्रणीतो धर्मः ह्यधर्मस्तद्विपर्ययः धर्मस्तद्विपर्ययः ह्यधर्मस्तद्विपर्ययः अधर्मस्तद्विपर्ययः वेदो नारायण साक्षात् वेदो नारायण साक्षात् वेदो नारायण साक्षात् वेदो नारायण साक्षात् स्वयंभूर् इति शुश्रुम स्वयंभूरिति शुश्रुम स्वयंभूर् इति शुश्रुम स्वयंभूरिति शुश्रुम वेद प्रणिहितो धर्मः यधर्मस्तद्विपर्ययः वेद प्रणहितो धर्मः अधर्मस्तद्विपर्ययः वेद प्रणिहितो धर्मः यधर्मस्तद्विपर्ययः वेद प्रणहितो धर्मः अधर्मस्तद्विपर्ययः वेदो नारायण साक्षात् स्वयंभूर् इति शुश्रुम वेदो साक्षात् स्वयंभूरिति शुश्रुम वेदो नारायण साक्षात् स्वयंभूर् इति शुश्रुम वेदो नारायण साक्षात् पूरा श्लोक वेद प्रणिहितो धर्मः यधर्मस्तद्विपर्ययः वेदो नारायण साक्षात् स्वयंभूर् इति शुश्रुम वेद प्रणहितो प्रणीतो धर्मः यधर्मस्तद्विपर्ययः वेदो नारायण साक्षात् शुश्रुम वेद प्रणिहितो धर्मः यधर्मस्तद्विपर्ययः वेदो नारायण साक्षात् स्वयंभूर् इति शुश्रुम वेद प्रणिहितो धर्मः Next verse. It is from chapter 3. Yamaraja instructs his messengers. Dharmam 6.3.19 is the shloka. Dharmam धर्मं tu sakshat तु साक्षात् bhagavat भगवत् pranitam प्रणीतं na vai viduhu न वैविदुः ऋषयः ऋषयः न अपि देवाः न अपि देवाः न सिद्धमुख्याः न सिद्धमुख्याः असुराः असुराः मनुष्याः मनुष्याः कुतः कुतः नु विद्याधर नु विद्याधर चारण चारण आदयः आदयः लाइन बाय लाइन सीखेंगे। धर्मम तो साक्षात भगवत प्रणीतम
धर्मं तु साक्षात् भगवत् भगवन् प्रणीतम् प्रणीतम् न वै विदुर ऋषयो नापि देवाः न वै न वै विदुरुषयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः न सिद्ध्या मुखया असुरा असुरा मनुष्याः मनुष्याः कुतो नु विद्याधर चारणादयः कुतो नु विद्याधरचारणादयः दो लाइन धर्मं तु साक्षात् भगवत् प्रणीतम् न वै विदुर ऋषयो नापि देवाः धर्मं तु साक्षात् भगवत् प्रणीतं न वै विदुरुषयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः कुतो नु विद्याधर चारणादयः न सिद्धमुखया असुरा मनुष्याः कुतो नु विद्याधरचारणादयः पूरा श्लोक धर्मं तु साक्षात् भगवत् प्रणीतम् न वै विदुर ऋषयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः कुतो नु विद्याधर चारणादयः धर्म तु साक्षात् भगवत् प्रणीतं न वै विदुरुषयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः कुतो नु विद्याधरचारणादयः Translation Real religious principles are enacted by the Supreme Personality of Godhead. Although fully situated in the mode of goodness, even the great rishis who occupy the topmost planets cannot ascertain the real religious principles, nor can the demigods or the leaders of Siddhaloka, to say nothing of the asuras, ordinary human beings, vidyadharas and charanas. Let us learn this in the tune. Dharmam tu sakshat bhagavat pranitam. धर्मं तु साक्षात् भगवत् प्रणीतं Dharmam tu sakshat bhagavat pranitam. धर्मं तु साक्षात् भगवत् प्रणीतं न वै विदुर्षयो नापि देवाः न वै विदुरुषयो नापि देवाः न वै विदुर्षयो नापि देवाः न वै विदुरुषयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः न सिद्ध्या मनुष्याः न सिद्धमुख्या असुरा मनुष्याः न सिद्ध्या मनुष्याः कुतो नु विद्याधर चारणादयः कुतो विद्याधरचारणादयः कुतो नु विद्याधर चारणादयः कुतो विद्याधरचारणादयः दो लाइन धर्मं तु साक्षात् भगवत् प्रणीतम् न वै विदुर्षयो नापि देवाः धर्मं तु साक्षात् भगवत् प्रणीतं न वै विदुर्षयो नापि देवाः धर्मं तु साक्षात् भगवत् प्रणीतम्
न वै विदुर्षयो नापि देवाः धर्मं तु साक्षात् भगवत् प्रणीतं न वै विदुर्षयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः कुतो नु विद्याधरचारणादयः न सिद्धमुख्यासुरामनुष्याः कुतो नु विद्याधरचारणादयः न सिद्धमुख्या असुरा मनुष्याः कुतो नु विद्याधरचारणादयः न सिद्धमुख्यासुरामनुष्याः कुतो नु विद्याधरचारणादयः पूरा श्लोक धर्मं तु साक्षात् भगवत् प्रणीतं न वै विदुर्षयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः कुतो नु विद्याधरचारणादयः धर्मं तु साक्षात् भगवत् प्रणीतं विदुर्षयो नापि One more time. धर्मं तु साक्षात् भगवत् प्रणीतं न वै विदुर्षयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः कुतो नु विद्याधरचारणादयः धर्मं तु साक्षात् भगवत् प्रणीतं न वै विदुर्षयो नापि देवाः न सिद्धमुख्यासुरामनुष्याः कुतो नु विद्याधरचारणादयः Next verse. Swayambhuhu. It is verse 6.3.20. Naradaha Shambhuhu Kumaraha Kapilaha Manuhu Prahladaha Janakaha Bhishmaha Balihi Vayyasakihi Vayam Vayyasakir Vayam. Okay, like that we have to say when we are in the shloka form. Now line by line. Swayambhur Narada Shambhuhu नारद शंभु Kumara Kapilo Manuhu Prahlado Janako Bhishmaha प्रहलादो जनको भीष्मः Balir Vayyasakir Vayam. बलिर्वयासकीर्वयम् दो लाइन. स्वयंभूर नारद शंभुहु कुमार कपिलो मनुहु प्रह्लादो जनको भीष्मः बलिर्वय्यासकिर्वयम् प्रह्लादो जनको भीष्मः बलिर्वयासकीर्वयम् पूरा श्लोक. स्वयंभूर नारद शंभुहु
कुमार कपिलो मनु प्रहलादो जनको भीष्मः बलिर्वय्यासकिर्वयम् स्वयंभूर्नारदः शम्भुः कुमारकपिलो मनुः प्रह्लादो जनको भीष्मः बलिर्वयासकीर्वयम्। ट्रांसलेशन अगला श्लोक के बाद देखेंगे. लेट अस लर्न दिस इन द ट्यून. स्वयंभूर्नारद शंभुः स्वयंभूर्नारदः शम्भुः स्वयंभूर्नारद शंभुः स्वयंभूर्नारदः शम्भुः कुमार कपिलो मनुः कुमारकपिलो मनुः कुमार कपिलो मनुः कुमारकपिलो मनुः प्रहलादो जनको भीष्मः प्रह्लादो जनको भीष्मः प्रहलादो जनको भीष्मः प्रह्लादो जनको भीष्मः बलिर्वय्यासकिर्वयम् बलिर्वयासकीर्वयम् बलिर्वय्यासकिर्वयम् बलिर्वयासकीर्वयम्। दो लाइन एक साथ. स्वयंभूर्नारद शंभुः कुमार कपिलो मनुः स्वयंभूर्नारदः शम्भुः कुमारकपिलो मनुः स्वयंभूर्नारद शंभुः कुमार कपिलो मनुः स्वयंभूर्नारदः शम्भुः कुमारकपिलो मनुः प्रहलादो जनको भीष्मः बलिर्वय्यासकिर्वयम् प्रह्लादो जनको भीष्मः बलिर्वयासकीर्वयम्। प्रहलादो जनको भीष्मः बलिर्वय्यासकिर्वयम् प्रह्लादो जनको भीष्मः बलिर्वयासकीर्वयम्। पूरा श्लोक. स्वयंभूर्नारद शंभुः कुमार कपिलो मनुः प्रहलादो जनको भीष्मः बलिर्वय्यासकिर्वयम् स्वयंभूर्नारदः शम्भुः कुमारकपिलो मनुः प्रह्लादो जनको भीष्मः बलिर्वयासकीर्वयम्। स्वयंभूर्नारद शंभुः कुमार कपिलो मनुः प्रहलादो जनको भीष्मः बलिर्वय्यासकिर्वयम् स्वयंभूर्नारदः शम्भुः कुमारकपिलो मनुः प्रह्लादो जनको भीष्मः बलिर्वयासकीर्वयम्। आज सीखा हुआ श्लोक एक बार मेरे से पारायण हुआ. 3 verses we have learned Bhagavatam ka. So first one 6.1.40 Yamaduta uchuhu veda pranihito dharmaha yadharmastadviparyayah vedo narayana sakshat स्वयंभूर इति सुश्रुमा. Chapter 3 Yamaraja instructs the messengers. 6.3.19 Dharmam tu sakshat bhagavat
प्रणीतं न वै विदुर्षयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः कुतो नु विद्याधर चारणादयः 6.3.20 स्वयंभोर्नारदः शम्भुः कुमारः कपिलो मनुः प्रह्लादो जनको भीष्मः बलिर्वैयासकिर्वयम् रिपीट आफ्टर मी हरे कृष्णा हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे हरे कृष्ण कृष्ण हरे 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 रामा हरे रामा हरे राम राम हरे राम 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 हरे हरे